Good evening, everybody. We are telling Ganesha Panjaratnam now. Mudakarata modakam sada vimukti sadakam kaladaravadam sakam vilasi logarakshakam anayakaikanayakam vinasi devadaityakam nadashubashunashakam namamitam vinayakam न तेतराति भीकरं न वोदितार्कभास्वरं न मत्सुरारिनिर्जरं न दादिकाबदुर्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्त्य दैत्यकुञ्जरं दरे दरोदरं वरं वरे भवत्रमक्षरं कृपागरं क्षमागरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनातिमार्जनं चिरञ्जनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रभञ्जनासभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् निदान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरम् वसन्तमेव योगिनम् तमेकदन्तमेव तम् विचिन्तयामि सन्ततम् महागणेश पञ्जरत्नमादरेण योऽन्वगम् प्रजल्पदि प्रवादये कृदीश्वरं गणेश्वरम् अरोगतामरोषतां सुसागिदीं सुपुत्रताम् समागिदायु अष्टपूदि अप्युपैरि सुचिरात्।